व्याजस्तुत्यलंकार। ओके। उक्तिर्व्याजस्तुतिः निंदा स्तुतिभ्यां स्तुति निंदयोः। हम्म, अयन्तु अलंकारः व्याजस्तुत्यलंकारः। व्याजस्तुतेः लक्षणं किम्? उक्तिर्व्याजस्तुतिर्निंदा स्तुतिभ्यां स्तुति निंदयोः इति वर्तते। अर्थात निंदा स्तुतिभ्यां स्तुति निंदयोः उक्तिः, उक्तिः नाम अभिव्यक्तिः व्याजस्तुत्यलंकारः। अर्थात कदाचित् स्तुतिः क्रियते। स्तुतिः नाम प्रशंसा, स्तोत्रम्। स्तुतिः स्तोत्रम्, प्रशंसा क्रियते, परन्तु the intention is to abuse him. अतः निन्दां कर्तुं वाच्यार्थः किं भवति? स्तुतिः भवति। व्यङ्ग्यार्थः किं भवति? निन्दा निंदा। भवति। कदाचित् निन्दा क्रियते, अभिव्यक्तिः किं भवति? स्तुतिः भवति। निन्दा निन्दा वाच्यार्थरूपेण निन्दा वर्तते, परन्तु व्यङ्ग्यार्थः स्तुतिः भवति। अर्थात् एवञ्च निन्दा स्तुतिभ्यां, निन्दया स्तुत्या च स्तुति निन्दयोः उक्तिः। निन्दया स्तुतिः क्रियते, स्तुत्या निन्दा क्रियते। तादृश अभिव्यक्तिः यदि भवति तर्हि व्याजस्तुत्यलङ्कारः इति उच्यते। अर्थात् तदेव उक्तं तत्र निन्दा व्याजेन स्तुतेः, स्तुतिव्याजेन निन्दायाः अवगमने व्याजस्तुतिः इति निष्कर्षः। तथा च व्याजस्तुतिः द्विविधा वर्तते। देयर आर टू टाइप्स ऑफ व्याजस्तुति। वन इज निंदया स्तुतिः and another one is स्तुत्या निंदा इति। एवञ्च क्रमेण व्याजेन स्तुतिः भवति, अर्थात् निंदा व्याजेन स्तुतिः क्रियते, व्याजस्तुतिः इति च व्युत्पत्तिः व्याजस्तुति शब्दस्य बोध्या। एवञ्च व्याजेन निंदा व्याजेन स्तुतिः, अतः व्याजस्तुतिः इति अस्य अलङ्कारस्य नाम अन्वर्थकं वर्तते। अस्य तदेव उच्यते अर्थात व्याजे व्याजस्तुतिः, वेर praise is expressed or suggested by apparent censure, or censure is expressed or suggested by apparent praise. The figure of speech is व्याजस्तुति अलंकार। व्याजेन, व्याजेन इत्यस्य निंदा व्याजेन स्तुतिः, व्याजरूपा स्तुतिः वा व्याजस्तुतिः इति उच्यते। Thus व्याजस्तुति is of two kinds: praise by apparent censure and the censure by apparent praise. Okay? इदानीम् उदाहरणं वर्तते, अत्र पश्यतु। अत्र उदाहरणं न लिखितं, परन्तु प्रत्येकरूपेण द्विविधस्यापि उदाहरणं लिखितं। निन्दया स्तुतेः, निन्दा क्रियते, परन्तु पर्यवसानं कुत्र भवति? स्तुतौ पर्यवसानं भवति, स्तोत्रे पर्यवसानं भवति। उदाहरणं कस्वर्धुनि विवेकस्ते नयसे पापिनोऽपि दिवम्। ओके? हे स्वर्धुनि, हे स्वर्धुनि इत्यस्य कः अर्थः? हे गंगे इत्यर्थः। स्वर्लोकस्य धुनि नाम स्वर्लोकस्य नदी, स्वर्लोकात् आगता नदी का? गंगा नदी। अतः हे स्वर्धुनि अर्थात हे गंगे ते विवेकः कः? नास्ति ते विवेकः।
तव युक्तायुक्तज्ञानं नास्ति इति निन्दा क्रियते गंगां प्रति। विवेकः ते ते विवेकः कः अर्थात तव विवेकः नास्ति इति गंगां प्रति निन्दां करोति। कुतः? ये जनाः आगत्य भवत्सु अर्थात गंगानद्यां ये जनाः स्नानं कुर्वन्ति तान् सर्वानपि भवती किं करोति? स्वर्गं नयसि। भवती स्वर्गं नयति। ज्ञातं वा? हाँ, एवं निन्दा क्रियते। दुष्टो वा भवतु, सज्जनो वा भवतु, दुर्जनो वा भवतु, यः कोऽपि आगत्य गङ्गानद्यां यदि स्नाति तर्हि सः स्वर्गं गच्छति। सर्वानपि स्वर्गं प्रति नयति किल भवति इति निन्दा क्रियते, परन्तु स्तुतिः ज्ञायते। अर्थात् गंगा किं करोति? सर्वानपि जनान् स्वर्गं नयति इति अत्र प्रशंसा कृता। परन्तु निन्दा व्याजेन प्रशंसा क्रियते। कस्वर्धुनि विवेकस्ते नयसे पापिनोऽपि दिवम् इति वर्तते। हे स्वर्धुनि, हे गंगे, कः ते विवेकः? नास्ति ते विवेकः। यस्मात् त्वं पापिनः दिवं नयसे, त्वं दिवं स्वर्गं नयसे इत्यत्र तव विवेकः नास्ति इति निन्दा कृता। एवञ्च निन्दा व्याजेन महापातकिनाम् अपि पापप्रशमनेन, अर्थात् यः कोऽपि दुर्जनः पातकी गंगायां यदि स्नाति तस्य पापं छित्त्वा तमपि पुरुषं स्वर्गं त्वं नयसे इति तस्य स्तुतिरेव कृता। समीचीनं वा? समीचीनं। तदेव उच्यते, ओ Ganges, what sort of wisdom is yours? You have no wisdom because you lead sinners to heaven. So this is the example of the first variety of Vyajastuti. Here the Ganges is apparently censured for lack of wisdom, but really it is a praise of her power to remove the sins and give happiness even to the worst sinners. स्तुतिरेव कृता इदानीं। अनन्तरम् इदानीं निन्दाव्याजेन स्तुतिः। स्तुतिव्याजेन क्वचित् निन्दा क्रियते। कस्ते शौर्यमदः योद्धुं त्वय्येकं सप्तिमास्तिते सप्त सप्तिसमारूढाः भवन्ति परिपन्थिनः इति वर्तते। एतदपि किं? निन्दया स्तुतिः। इदानीं निन्दा क्रियते, परन्तु स्तुतौ पर्यवसानं भवति। कस्ते शौर्यमदः योद्धुं त्वय्येकं सप्तिमास्तिते। अत्र योद्धुं, युद्धं कर्तुं राजा एकम् अश्वम् आरोहति। ज्ञातं वा? युद्धं कर्तुं రణाङ्गणं प्रति राजा एकम् अश्वम् आरुह्य युद्धभूमिं प्रति गच्छति। इति तच्छत्रवः सप्ताश्वसमारूढाः भवन्ति। अयं राजा पुनः एकम् अश्वं समारुह्य यदि युद्धं प्रति गच्छति तर्हि तस्य शत्रवः सप्त अश्वान् आरुह्य गच्छन्ति। सप्त अश्व आरूढाः भवन्ति इति उच्यते। तस्मात् मास्तु राज्ञः शौर्यमदः इति अत्र निन्दा कृता। राज्ञः निन्दा कृता।
अर्थात् राज्ञः निन्दा किल अत्र भवतः समीपे एकः एव अश्वः वर्तते एकम् एव अश्वम् यदि भवान् आरोहति तर्हि शत्रवः पश्यतु शत्रवः 7 अश्वारूढाः भवन्ति इति तव समीपे किमपि नास्ति यतः एकमेव अश्वम् आरोहति भवान् शत्रवः 7 अश्वान् आरोहन्ति इति अत्र राज्ञः निन्दा कृता परन्तु निन्दाव्याजेन राज्ञः स्तुतिः एव अत्र कृता वर्तते कुतः इति चेत् अत्र शब्दस्वारस्यं शब्दं स्वीकृत्य मया तु अर्थः प्रकटितः अर्थेन किमपि न ज्ञानं भवति अत्र शब्दस्वारस्यं वर्तते कस्ते शौर्यमदः हे राजन् तव समीपे शौर्यं वर्तते इति मदः मास्तु कुतः यदि भवान् एकम् अश्वम् आरोहति तव शत्रवः 7 अश्वान् आरोहन्ति इति उक्तम् अत्र निन्दा राज्ञः परन्तु स्तुतिः कथं नाम योद्धुं त्वय्येकं सप्तिमास्तिते 7 समारूढाः भवन्ति परिपन्थिनः परिपन्थिनः शत्रुवः किं कुर्वन्ति 7 समारूढाः 7 समारूढाः नाम 7 अश्वसमारूढाः भवन्ति इति उक्तं परन्तु 7 समारूढाः 7 इति 7 अश्वानाम् आयोजनं कुत्र वर्तते सूर्यमण्डले वर्तते सूर्यस्य रथे कति अश्वाः सन्ति 7 अश्वाः सन्ति ज्ञातं वा सूर्यस्य रथे 7 अश्वाः सन्ति यदि युद्धं प्रति एकम् अश्वम् आरोह्य यदि राजा साक्षात् युद्धं प्रति झटिति आगच्छति तर्हि शत्रवः 7 अश्वसमारूढाः भवन्ति अर्थात् सूर्यमण्डलं प्रति गच्छन्ति इत्यर्थः अर्थात् अत्र युद्धभूमौ मरणं सम्प्राप्य सूर्यमण्डलं भित्त्वा स्वर्गं गच्छन्ति इति अर्थः अर्थात् किमुक्तम् अत्र राज्ञः शौर्यं कथं वर्तते इति राज्ञः प्रशंसा एव कृता ज्ञातं वा अत्र नास्ति महाभारते कश्चन श्लोकः वर्तते द्वाविमो पुरुषौ लोके किं द्वाविमो पुरुषौ लोके सूर्यमण्डलभेदिनो परिव्राट् योगयुक्तश्च रणे चापि अभिमुखो हतः इति वर्तते द्वाविमो पुरुषो लोके देयर आर 2 पर्सन्स सूर्यमण्डलभेदिनौ सूर्यमण्डलं भित्त्वा स्वर्गं गच्छन्ति there are 2 persons are having that type of capacity they will break the surya mandala and they will go to swarga straightly the 2 persons one is a parivrajaka a sannyasi yes because from the power of yoga after his death straightly he moves to surya mandala and then swarga that parivrajaka and another one is yascha rane abhimukhe hataha yaha yuddham कृत्वा युद्धे शत्रोः पुरतः साक्षात् मरणं प्राप्नोति सः सेनायां भवः सैनिकः योद्धा साक्षात् सूर्यमण्डलं भित्त्वा स्वर्गं गच्छति इति वर्तते so there are 2 persons are having the capacity to break the surya mandala and through surya mandala they will go to swarga तदेव इदानीम् उच्यते सूर्यमण्डल गमनम्
इदानीम् तदेव उक्तं, हे राजन्, यदि भवान् एकं सप्तिम् आरोहति, अर्थात् एकस्य अश्वस्य उपरि यदि भवान् युद्धार्थम् आगच्छति, तर्हि शत्रवः सप्तसप्तिसमारूढाः भवन्ति। अर्थात् सप्तसप्तिः कुत्र वर्तते? सूर्यमण्डले वर्तते। एवञ्च they will die here and straight away they will go to, through Surya Mandala they will go to Swarga. Okay, तदेव उक्तम्। एवञ्च निन्दारूपेण अत्र स्तुतिः कृता। राज्ञः निन्दा इति श्रूयते, परन्तु स्तुतिरेव कृता। अर्थात् राज्ञः पुरतः युद्धभूमौ यः कोऽपि स्थातुं न शक्यते, सर्वे जनाः मरणं प्राप्नुवन्ति इति राजानम् उद्दिश्य निन्दारूपेण स्तुतिरेव कृता। तदेव वर्तते। निन्दाव्याजेन राज्ञा युद्धे हताः सूर्यमण्डलं भित्त्वा दिवं गच्छन्ति इति शौर्यस्तुतिरेव क्रियते इति निन्दया स्तुतिरूपा व्याजस्तुतिः वर्तते। अत्र सप्तसप्तयः, सप्तसप्तयः इत्यस्य सप्त मीन्स् 7, सप्तयः मीन्स् सप्तिः मीन्स् अश्वः, अश्वः, सप्तयः मीन्स् अश्वाः, यस्य सः सप्तसप्तयः कः? सप्त सप्तयः, यस्य सः सप्तसप्तयः सूर्यः, सप्तचते सप्तयश्च सप्तसप्ततयः इति कर्मधारय समासः। एकः समासस्तु बहुव्रीहिः। उभयतापि सप्तसप्तिसमारूढाः नाम सूर्यमण्डलं प्रति गच्छन्ति इति अर्थः। अर्थात् यदि राजा आगच्छति युद्धं प्रति, तर्हि सर्वे मरणं प्राप्य सूर्यमण्डलं भित्त्वा स्वर्गं प्रति गच्छन्ति इति राज्ञः स्तुतिरेव अत्र कृता वर्तते। स्तुत्या निन्दा कुत्र अवगतिः भवति? साधु दूति पुनः साधु कर्तव्यं किमतः परम् यन्मदर्थे विलूनासि दन्तैरपि नखैरपि। अत्र उक्तं काचित् नायिका वर्तते। नायिका किं कृतवती? दूतीं प्रति उक्तवती, हे दूती, भवती उद्यानवनं प्रति गत्वा तत्र मम नायकः वर्तते, तं नायकम् आनय इति उक्तवती। इयं दूती किं कृतवती? उद्यानं प्रति गतवती। गत्वा किं पुनः प्रत्यागतवती। तां दूतीं प्रति इदानीं नायिका वदति, मदर्थे मम कृते भवती अतीव कष्टं स्वीकृतवती। कुतः? तत्र उद्यानं वनं प्रति गन्तव्यमासीत्। मार्गमध्ये कण्टकाः सन्ति। कण्टकाः, कण्टकाः मीन्स् वाट्? I don't know English name. Sharp, no, sharp edged, sharp edged. Okay, it is like arrows, sharp edged. Okay, kantaka. Yes, like that. So दूती तत्र गमन प्रसंगे कण्टकाः आसन्, अतः तन्मध्ये गत्वा भवती पुनः आगतवती। अतः किमभूत्? अतः किमभूत्? अथवा अन्यदपि वक्तुं शक्यते। मदर्थे मत्कृते त्वं किं कृतवती? इतः तावत् दूरं गत्वा पुनः अत्र आगतवती, परन्तु गमनप्रसङ्गे किमपि नासीत्। आगमनप्रसङ्गे पुनः तव शरीरस्य उपरि नखक्षताः वर्तन्ते, दन्तक्षताः वर्तन्ते। नखक्षताः
वर्तन्ते शरीर उपरि दन्तक्षताः अपि वर्तन्ते मदर्थं भवती अतीव कष्टं स्वीकृतवती इति स्तुतिः कृता अतः मम प्राणमित्र आसीत् भवति मदर्थं तस्य नायकम् आनेतुं तत्र गत्वा केनापि कारणेन नखक्षतं दन्तक्षतम् अनुभूय अत्र आगतवती वर्तते इति सखीं प्रति स्तुतिं करोति नायिका अनेन मार्गेण किं करोति अनेन व्याजेन छलेन दूत्याः निन्दां कृतवती अहं पुनः नायकम् आनय इति मया भवती प्रेषितवती त्वं पुनः तत्र तेन साकं विहारं कृत्वा नखक्षतं दन्तक्षतं स्वीकृत्य अत्र आगतवती मया यत् कर्तव्यम् आसीत् तत् त्वया एव सर्वम् अनुभूतम् इति स्तुतिव्याजेन निन्दा कृता दूतीं प्रति ज्ञातं वा तदेव उच्यते साधु दूती पुनः साधु तदेव उच्यते वेल डन दूती go between well done what more could have been done than this itah param kim upakaram kartum shakyate मां प्रति किम् उपकारं कर्तुं शक्यते यतः on my account for helping me you have been wounded by teeth and nails no this is the example of the second variety of Vyajastuti. Here censure is meant by apparent praise. This is said by the heroine to her female messenger who was sent to fetch her lover but who returned after enjoying his company bearing the marks of enjoyment on her person. Here the apparent praise, oh, well done, what more could you have been done than this, is really meant to censure her for misconduct, bad conduct. Got it? अतः दूतीं प्रति इदानीं निन्दामेव कृतवती परन्तु आरम्भे किं ज्ञायते स्तुतिव्याजेन निन्दां कृतवती इदानीम् अस्यैव अपरम् उदाहरणं वर्तते पश्यतु अर्धं दानववैरिणा गिरिजयाप्यर्धं शिवस्य हृतं देवेत्थं जगतीतले स्मरहर अभावे समुन्मीलति गंगा सागरमंबरम शशिकला नागादिपक्ष्मातलम सर्वज्ञत्वम् अधीश्वरत्वम् अगमत् त्वां मांच भिक्षाटनम् अत्यन्तं समीचीनं वर्तते अयं श्लोकः इदानीम् उच्यते शिवं प्रति स्तुतिः क्रियते शिवं प्रति कश्चन भक्तः शिवम् उद्दिश्य एवं स्तुतिं करोति किं करोति अनया स्तुत्या निन्दा एव कृता अनेन कविना कथम् अर्धं दानववैरिणा गिरिजयाप्यर्धं शिवस्य हृतम् ईश्वरस्य अर्धं पुनः अर्धं ईश्वरस्य शिवलिंगम् आसीत् किल अर्धं पुनः दानववैरिणा अर्धं दानववैरिणा गिरिजयाप्यर्धं शिवस्याहृतम् हरिः दानववैरी कः हरिः हरिणा अर्धं स्वीकृतम् अनन्तरं पार्वती वर्तते
पार्वती अपि शिवस्य अर्धभागं स्वीकृतवती अर्थात् पार्वती अर्धांगी इति उच्यते शिवस्य अर्धभागः एवं वर्तते किल अत्र पुनः पार्वत्याः भागः एतत् पुनः हरेः भागः एकस्मिन् लिङ्गमध्ये अत्र हरिः वर्तते क्वचित् प्रदेशे अत्र अर्धभागे शिवः इति वर्तते परन्तु शिवस्य भागं केन अपहृतम् अर्धभागं पार्वत्या यः शिवस्य अर्धांगी किल सा शिवस्य अर्धभागे पार्वती वर्तते अतः शिवस्य अर्धभागं पार्वती हृतवती अन्यत् पुनः अर्धभागं हरिः अपहृतवान् हरिः विष्णुः अपहृतवान् अनन्तरं देवेत्तं जगतीतले स्मरहरा भावे समुन्मीलति अतः किमभूत् स्मरहरः कः स्मरस्य हरणं केन कृतं शिवेन स्मरस्य नाशः मन्मथस्य नाशः केन आचरितं मन्मथं संहृतवान् कः शिवः एवञ्च हे देवा इति राज्ञं राजा वर्तते किल राजानम् उद्दिश्य कविः वर्णयति हे राजन् भूतले एवं संवृत्तम् शिवस्य अर्धभागः हरिणा अपहृतः अपरः अर्धभागः पार्वत्या अपहृतः इदानीं शिवः लोके नास्ति स्मरहर अभावे समुन्मीलति शिवस्य अभावः इदानीं जगति सम्प्राप्तम् तदानीं शिवस्य हरि ओं पश्यतु अत्र शिवस्य शिरसः उपरि गंगा आसीत् यदा पार्वती अर्धभागं स्वीकृतवती हरिः अर्धभागं स्वीकृतवान् तदा शिवस्य शिरसः उपरि गंगा आसीत् किल सा किं करोति इदानीं सा किं कृतवती साक्षात् ततः अवरुह्य समुद्रं प्रति गतवती कुतः शिवः नास्ति अतः गंगायाः स्थानं नास्ति किल शिवः शिवस्य अर्धभागः हरिणा अपहृतः अपरः अर्धभागः पार्वत्या अपहृतः शिवः नास्ति अतः गंगा मम स्थानं कुत्रापि नास्ति शिवः एव नास्ति जगतीतले इति भावनया सा गंगा किं कृतवती समुद्रं प्रति गतवती अनन्तरं गंगासागरम् अंबरं शशिकला चंद्रः आसीत् शिवस्य शिरसः उपरि चंद्रः दृष्टवान् मम शिरसः स्थानमेव नास्ति यतः शिवः नास्ति इदानीं शिवस्य अर्धभागः पार्वती स्वीकृतवती अर्धभागः हरिः स्वीकृतवान् एवञ्च इदानीं मम स्थानं नास्ति इति चंद्रः किं कृतवान् झटिति उत्क्रमणं कृत्वा आकाशं प्रति गतवान् चंद्रः अतः आकाशमध्ये वर्तते गंगा कुत्र गतवती सागरं प्रति गतवती पातालं प्रति गंगा गतवती नागाधिपः आसीत् शिवस्य आभरणरूपेण नागाधिपः आसीत् वासुकिः सः किं कृतवान् सः क्ष्मातलं पातालं प्रति गतवान् गंगा सागरम् अंबरं शशिकला नागाधिपः कुत्र गतवान् क्ष्मातलं नाम पातालं प्रति गतवान् राजानम् उद्दिश्य अयं कविः वदति शिवस्य समीपे सर्वज्ञत्वम् आसीत् ईश्वरत्वम् आसीत् किल सर्वज्ञत्वम् ईश्वरत्वं त्वयि आगतम् ज्ञातं वा समीचीनम् इतः उपरि समीचीनम् एतदेव किम् अनन्तरं शिवस्य हस्ते किम् आसीत् भिक्षापात्रम् आसीत् तद् भिक्षापात्रं मां प्रति आगतम् मम समीपे भिक्षापात्रं वर्तते इति कविः वर्णयति समीचीनं वा अस्य अभिप्रायः कः अस्य अभिप्रायः भवतः समीपे विपुलं धनं वर्तते परन्तु भवान्
कवीनां कृते किमपि न प्रयच्छति अतः अस्माकं समीपे धनं नास्ति भिक्षापात्रं वर्तते केवलम् इति कविः राजानं निन्दति स्तुतिव्याजेन राज्ञः निन्दा अत्र कृता वर्तते ज्ञातं वा Naiva Ninda Kutra You Asti. don't understand. No. Yeah, no. Aham नैव अयं कविः प्रशंसामहं पश्यामि, किन्तु न निन्दां न. अत्र प्रशंसनमेव अत्र प्रशंसनं कृतमेव वर्तते Mhm. राजन् तव समीपे शिवस्य समीपे यदीश्वरत्वम् आसीत् सर्वज्ञत्वं. सर्वज्ञत्वम् आसीत् तत्सर्वं कुत्र गतं तव समीपं प्रति आगतम् Mhm. भवान् सर्वज्ञः इदानीं भवान् ईश्वरः परन्तु शिवस्य समीपे भिक्षापात्रम् आसीत् किल तत् मां प्रति आगतं मम समीपे भिक्षापात्रं वर्तते अर्थात् अहं दरिद्रसम्पन्नः भवताम् आस्थाने अहं कविः Mhm. परन्तु इदानीं मम समीपे दरिद्रता वर्तते Ah. अतः भवान् किमपि धनं न प्रयच्छति Ah. इति वक्तव्यमासीत् अतः किं कृतवान् शिवस्य समीपे यद् ददातु. भिक्षापात्रमासीत् तद् मां प्रति आगतम् अहं सर्वत्र भिक्षाम् अटन्नस्मि इदानीं कुतः तव समीपे सर्वज्ञत्वं वर्तते ईश्वरत्वं वर्तते परन्तु कदापि धनं न प्रयच्छति अतः अहं किं करोमि सर्वत्र भिक्षां करोमि इति कविः राजानं स्तुतिं कुर्वन्नेव कवीनां स्थितिः परिस्थितिः कथं वर्तते इति निन्दां प्रकटितवान् अतः अत्र ज्ञातं वा सूक्ष्मरूपेण सम्यक् उक्तवान् किं ईश्वरस्य अतिसूक्ष्मरूपेण निन्दां करोति. अतिसूक्ष्मरूपेण निन्दां करोति. अतिसूक्ष्मरूपेण निन्दां करोति समीचीनं न ज्ञायते सर्वेषां अतः एतत् सर्वम् आलोच्य अयं वदति कविः ईश्वरस्य समीपे किं किं वर्तते इति सर्वं दृष्टवान् चन्द्रः आसीत् इदानीम् ईश्वरः नास्ति चन्द्रः आकाशं प्रति गतवान् गङ्गा आसीत् सागरं प्रति गतवती अनन्तरं किम् आसीत् नागः आसीत् आभरणत्वेन अत्र नागः आसीत् नागः पातालं प्रति गतवान् अनन्तरं सर्वज्ञत्वम् आसीत् ईश्वरत्वम् आसीत् त्वां प्रति सर्वज्ञत्वम् ईश्वरत्वम् आगतम् इति स्तुतिं कृतवान् स्तुतिव्याजेन परन्तु भिक्षापात्रम् आसीत् किल तत् कुत्र गतं मां प्रति आगतं राजन् तव आस्थाने अहं कविः मम स्थितिं पश्यतु सर्वत्र भिक्षाम् अटामि अहम् अर्थात् भवान् अत्यन्तं लुब्धः किमपि धनं न प्रयच्छति पंडितानां पोषणं न करोति भवान् इति निन्दां कृतवान् मम एकः प्रश्नः अस्ति वदतु भवान् वदति यत् क्ष्मातलम् अस्ति पाताललोकं किन्तु शब्दकोशे उच्यते यत् एतत् अस्ति भूतलं भूतलं नाम पातालमेव एतत् समानम् अस्ति भूमिरचलानन्त रसा विश्वम्भरा क्षमा इति वर्तते क्ष्मा इत्यस्य भूतलम् इत्यर्थः भूतलं नाम किं पातालमेव भूमेः अधोभागे पातालं वर्तते ज्ञातं वा हरि ओम् अलेक्साण्डर् महोदय एतत् ज्ञातम् अस्ति मध्ये वर्तते अत्र पश्यतु भूमिः अत्र वर्तते भूमिः अस्य उपरि किं वर्तते भूः भुवः स्वहः महः जनः तपः सत्यम् इति सप्तलोकाः भूमेः भूमिं स्वीकृत्य सप्तलोकाः अत्र उपरि वर्तन्ते भूमेः अधोभागे अतल वितल सुतल रथातल तलातल महातल पाताल इति पातालप्रदेशः अधोभागे वर्तते पाताले नागाः सन्ति पाताललोके
नागाः सन्ति इति प्रथा वर्तते ज्ञातं वा अतः वासुकिः कुत्र गतवान् पातालं प्रति गतवान् श्मातलं नाम भूतलं भूतलं नाम भूमेः अधोभागे भूतलम् अधोभागो नाम रसातल तलातल पाताल इति लोकाः सन्ति किल तत्र नागाः गतवन्तः इत्यर्थः अर्धं दानववैरिणा गिरिजयाप्यर्धं शिवस्याहृतं देवेत्थं जगतीतले स्मरहरा भावे समुन्मीलति गङ्गासागरमम्बरं शशिकला नागादिपक्ष्मातलं सर्वज्ञत्वम् ईश्वरत्वम् अगमत्वां मां च भिक्षाटनम् तस्मिन् पात्रे भिक्षापात्रमपि आसीत् सः ईश्वरः भिक्षाम् अटति स्म भिक्षाम् अटति स्म किल भिक्षां स्वीकरोति स्म तत्र तत्र गत्वा तादृशक्रिया इदानीं मां प्रति तादृशक्रिया मां प्रति आगता वर्तते अर्थात् अहं भिक्षा तत् समीपे यद् भिक्षापात्रमासीत् तां भिक्षापात्रम् अहं तं भिक्षापात्रम् अहं स्वीकृत्य भिक्षाटनकर्मणि अहं निरतः अर्थात् भवताम् आस्थाने अहं कविरूपेण आस्थितः परन्तु दरिद्रसम्पन्नः ईश्वरस्य भिक्षाटनक्रिया मां प्रति आगता वर्तते इति राजानं सूक्ष्मरूपेण राज्ञः निन्दा अत्र अभिव्यज्यते अतः अत्र स्तुत्या निन्दा अवगमनरूप व्याजस्तुतेः उदाहरणम् हरये नमः।